गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। लोकः अथवा मनुष्यः यथा सृजति तदानुगुण्येन ईश्वर सृष्टिरपि अवगन्तुं शक्यते। मनुष्यः जानाति किं करोति, जानाति इच्छति करोति। जानाति इत्यस्य अर्थः आदौ ಏನಪ್ಪ ನನ್ನ ಬ್ರೈನೇ ಹೋಗ್ತಾ ಇದೆ, ನನಗೆ ಮೆಮೊರಿ ಆಗಲ್ಲ. ಏನು ಹೀಗೆ ಮಾಡಿದರೆ ಏನು ಮಾಡುವುದು ಪ್ರಯೋಜನ? ಜಾನಾತಿ ಪಶ್ಯತಿ, ಜಾನಾತಿ ಇತ್ಯುಕ್ತೆ ಪಶ್ಯ. ಇವತ್ತು ಸುಮ್ಮನೆ ಓದಿಬಿಡ್ತೀನಪ್ಪ. ಐ ಥಿಂಕ್ ನಾನು ಏನು ಏನು ಹೌದು, ರೆಕಾರ್ಡ್ ಸ್ಟಾಪ್ ಮಾಡಿದರೆ ಓಕೆ. ಹಲೋ, ನಾನು ರೆಕಾರ್ಡ್ ಮಾಡಲ್ಲ ಅದನ್ನು. ದಟ್ಸ್ ಬೆಟರ್. ಐ ಥಿಂಕ್ ನಾನು ಮಿಸ್ಟೇಕ್ ಮಾಡಿದ್ದು ಈಗ ಹೇಳ್ತೀನಿ ನೋಡಿ. ಈಗ ಕೇಳಿಸ್ತಾ ಇದೆ. ಐ ಥಿಂಕ್ ಅದು ಏನಿದೆ, ಲೌಡ್ ಸ್ಪೀಕರ್ ಇದೆ ನೋಡಿ. ಆ ಲೌಡ್ ಸ್ಪೀಕರ್ ಆನ್ ಮಾಡಿದೆ, ಅದಕ್ಕೋಸ್ಕರ ಹಾಗೆ ಇದೆ. ಅದು ನನಗೆ ಅದು ಹೇಗಿರುತ್ತದೆ ಅಂದರೆ ಅದು ಗೊತ್ತಾಗಲ್ಲ ನಮಗೆ. ಲೌಡ್ ಸ್ಪೀಕರ್ ಆನ್ ಇದೆ ಅನ್ನುವುದು ಗೊತ್ತಾಗಲ್ಲ. ಇಯರ್ಫೋನ್ ಇಟ್ಟರೆ ಲೌಡ್ ಸ್ಪೀಕರ್ ನಿಂತು ಹೋಗ್ತದೆ, ಕಂಡು ಬರಲ್ಲ. ಲೌಡ್ ಸ್ಪೀಕರ್ ಆನ್ ಇದೆ ಎಂದು ನಿಮಗೆ ಸರಿಯಾಗಿ ಕೇಳಿಸಲ್ಲ. ನೀವು ಹೌದು, ಬಟ್ ನಮಗೆ ಹೇಗೆ ಗೊತ್ತಾಗಬೇಕು? ಓಕೆ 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 ನೀವು ಹೇಳುವುದಕ್ಕೆ ಬಿಡಲ್ಲ, ನಾನು ಇಯರ್ಫೋನ್ ತೆಗೆದು ಬಿಡಲ್ಲ. ಆಯಿತು, ನಿಮಗೆ ಅದೇ ಇಷ್ಟವಾದರೆ ಹಾಗೆ ಮಾಡ್ತೀನಿ. ಆಯಿತು. ಯಹ ಸಹ ಸರ್ವಜ್ಞ ಸ್ವಾಭಾವ್ಯಾತ್, ಸಹ ಸರ್ವಜ್ಞ ಸ್ವಾಭಾವ್ಯಾತ್ ಆತ್ಮ ಏಕಃ ಏವ ಸನ್ ಈಕ್ಷತ ಇತಿ ವಾಕ್ಯಂ. ಆಕ್ಷೇಪಂ ಕರೋತಿ ನನು ಪ್ರಾಗುತ್ಪತ್ತೇಃ ಅಕಾರ್ಯಕರಣತ್ವಾತ್ ಕಥಮೀಕ್ಷಿತವಾನ್. ಶ್ರೂಯತೆ, ಕೇಳಿಸ್ತಾ ಇದೆ? ಹಲೋ, ಕೇಳಿಸ್ತಾ ಇದೆ? ಕೇಳಿಸ್ತಾ ಇದೆಯಾ? ಓಕೆ. ನಾನು ಪ್ರಾಗುತ್ಪತ್ತೇಃ ಅಕಾರ್ಯಕರಣತ್ವಾತ್ ಕಥಮೀಕ್ಷಿತವಾನ್ ಆಕ್ಷೇಪಂ ಕರೋತಿ. ಈಕ್ಷಣಾರ್ಥಂ ಇಂದ್ರಿಯಮನಾಂಸಿ ಅಪೇಕ್ಷಿತಾನಿ. ಮನುಷ್ಯಸ್ಯ ಇಂದ್ರಿಯಮನಾಂಸಿ ಸಂತೀತಿ ಸಹ ಈಕ್ಷಿತುಂ ಶಕ್ನೋತಿ, द्रष्टुं शक्नोति, संकल्पं कर्तुं शक्नोति, क्रियांच कर्तुं शक्नोति. ईश्वरस्य सृष्टेः पूर्वम् एकत्वात् देहेन्द्रियादिरहितत्वात् अत्र पश्य. देहेन्द्रियादिरहितत्वात् कथं प्रागुत्पत्तेः
अकार्यकरणत्वात् कथं ईक्षितवान् तस्य परिहारः क्रियते नायं दोषः सर्वज्ञस्वभाव्यात् अत्र दोषो नास्ति। कुत चेत् सर्वज्ञस्वभाव्यात् ईश्वरः स्वभावेनैव सर्वज्ञः इति तस्य देहेन्द्रियनिमित्तं ज्ञानं न भवति। मनुष्यस्य ज्ञानम् इन्द्रियमनोनिमित्तम्। ईश्वरः इन्द्रियमनोभिः रहितोपि साक्षात् द्रष्टुं शक्नोति, ज्ञातुं शक्नोति। इन्द्रियमनोभिः रहितोपि ज्ञातुं शक्नोति सर्वज्ञस्वभाव्यात्। तथा च मन्त्रवर्णः अपाणिपादो जवनो गृहीता इत्यादि। एतत् मन्त्रं श्रुतेः को मन्त्रः श्वेतास्तरोपनिषदः मन्त्रः अपि एवं वर्णयति। तथा च मन्त्रवर्णः अपाणिपादो जवनो गृहीता। पाणिपादरहितोपि पाणिरहितोपि गृहीता, पादरहितोपि जवनः इति वेगेन गन्ता इति। अनेन ज्ञायते इन्द्रियैर्विनापि कर्मेन्द्रियैर्विनापि गच्छति, गृह्णाति। तथैव ज्ञानेन्द्रियरहितोपि जानाति, मनसा रहितोपि चिन्तयति। परमात्मनः चिन्तनादिकार्याणि स्वरूपभूतान्येव, न तु इन्द्रियसापेक्षानि। मनुष्याणाम् अल्पज्ञत्वात् उपाधिसापेक्षानि सापेक्षः सर्वोपि व्यवहारः। मनुष्याणां व्यवहारः उपाधिसापेक्षः, किन्तु ईश्वरस्य सर्वोपि व्यापारः इन्द्रियमनोनिरपेक्षः। इन्द्रियमनोनिरपेक्षः कथं भवति? चैतन्यमात्रत्वात्। अत्र यस्य इन्द्रियसमेतमेव इन्द्रियसहितस्य इन्द्रियव्यापारो भवति, मनस्सहितस्य मनोव्यापारो भवति। एतत्तु सुखेन अवगन्तुं शक्यते अस्मदनुभवसिद्धत्वात्। किन्तु परमात्मा तदा इन्द्रियमनोरहितः एकः चैतन्यस्वरूपः। तादृशचैतन्यमात्रस्वरूपः परमात्मनि कथम् इन्द्रियव्यापारः मनोव्यापारः युज्यते इति सन्देहो भवति। कथम् इन्द्रियव्यापारः मनोव्यापारः तस्मिन् परमात्मनि कथं युज्यते? देहेन्द्रियादिरहितः उपाधिरहितः कथं युज्यते? अत्र तु प्रत्यक्षप्रमाणं न वेदयति, प्रत्यक्षप्रमाणं न ज्ञापयति, अनुमानेनापि न शक्यते ज्ञातुम्। अत्र केवलं श्रुतिरेव शरण्यम् अस्माकम् अस्मिन् विषये। अत्र श्रुत्यागत्य ब्रूते इन्द्रियमनोरहितोपि उपाधिरहितोपि परमात्मा सर्वं व्यवहारं कर्तुं शक्नोति इति। अत एव अपाणिपादो जवनो गृहीता इत्यादि। केनाभिप्रायेण इति आह लोकान् एवम् ईदृशः परमात्मा केन अभिप्रायेण ईक्षते? अभिप्रायः इत्युक्ते विषयम्। अभिप्रायः इत्युक्ते कं विषयम् ईक्षते। ईक्षता इति यदुक्तम्, ईक्षते यद्यपि वर्तमानकालिकरूपं तथापि तत्र भूतकालिकरूपत्वेन ग्रहीतव्यः। सृष्टेः पूर्वम् ईश्वरः ऐक्षत इति वक्तव्यमासीत्। छन्दसि कालानियमः इति नियमानुगुण्येन वर्तमानकालिकलट् लकाररूपे सत्यपि भूतकालिकरूपत्वेन ग्राह्यः। अर्थः भूतकालिक अर्थः एव ग्राह्यः। वेदे
सर्वत्र कालनियमो नास्ति। यः कश्चन लकारः यस्मिन् कस्मिन्नपि अर्थे यः कश्चन लकारः यस्मिन् कस्मिन्नपि अर्थे अन्यलकारार्थे प्रयुज्यमानः दृश्यते तथा वैदिकप्रयोगः पाणिनिना उक्तः छन्दसि कालानियमः इति। केवल धातोरर्थः मात्रग्राह्यः, कालस्तु अनियतः। अनियमः इत्युक्ते अनियतः, तत्प्रसङ्गानुसारेण यो कालः युज्यते स ग्राह्यः। अत एव अत्र भूतकालत्वात् सृष्टेः पूर्वकालीनत्वात् ऐक्षता इति रूपं ग्राह्यम्। अस्तु, अनन्तरम् अत्र केनाभिप्रायेण किं विषयकतया सः ईक्षते। ऐक्षता इत्युक्ते किमैक्षता इति। केन अभिप्रायेण इत्युक्ते कं विषयम् ऐक्षता इति। तत्र सृष्टिरेव नासीत्, इन्द्रियमनांसि नासन्, अत एव किं द्रष्टुं शक्नोति, दर्शनाय किमपि नास्त्येव। अत एव उच्यते केनाभिप्रायेण इत्याह लोकान्। उपनिषत् मन्त्रः ब्रूते स ईक्षता लोकान् सृजा इति। लोकान् अहं सृजै इति सृजै सृजावहै सृजामहै इति विधिलिङ्ग रूपं। सृज धातोः विधिलिङ्ग रूपमिदम्। अत एव सृजै इति वक्तव्यं। लोकान् अहं सृजै इति तस्य संकल्पः। आदौ ईक्षणम्, ईक्षणात् परं संकल्पः। अयमत्र केनाभिप्रायेण इत्याह लोकान्। कान् लोकान् सृजति, अम्बप्रभृतीन् प्राणिकर्मफलोपभोगस्थानभूतान् न सृजै सृजेऽहम् इति। अहं सृजे, अहं सृजामि इति संकल्पम्। सृजै एव युज्यते, यद्यपि भाष्यकारैः सृजे इति आत्मनेपदिरूपं दत्तं, उभयपदिरूपं उभयपदि धातुः सृजे इति भाष्यकारः वर्तमान लट् लकारः अर्थत्वेन दत्तः, किन्तु विधिलिङ्गरूपमेव युक्ततरं भाति। प्रसङ्गानुगुण्येन सृजै इत्येव भवति। अम्बप्रभृतीन्, अम्बः इति अग्रे आगामिवाक्यम् अग्रिमवाक्यमस्ति। प्राणिकर्मफलोपभोगस्थानभूतान्। अम्बः इति लोकस्य नाम। अम्बः कथं लोकस्य नाम भवति इत्युक्ते अग्रिममन्त्रे अयमर्थः स्पष्टी भविष्यति। लोकाः किमर्थाः? लोकाः के जीवानां सुखोपभोग, सुखं वा दुःखं वा, जीवानां प्राणिनां कर्मफलस्य उपभोगस्थानं लोकः उच्यते। प्राणिनां स्वकीयकर्मफलस्य उपभोगस्थानं प्राणिनां कर्मफलस्य उपभोगस्थानं लोकः उच्यते। वैदेशिकमतेषु लोकस्य अर्थः अयं न भवति। यद्यपि सुखदुःखभोगस्थानं, किन्तु तत् सुखदुःखं कथमायाति तत्र भेदो अस्ति। तव पुण्यपापानुगुण्येन सुखदुःखरूपलोकाः नायान्ति अब्रहं मतानुगुण्येन। अब्रहं मतानुगुण्येन सुखदुःखरूपलोकाः द्वौ एव लोकौ स्तः। एकः सुखलोकः, सुखमयलोकः, अन्यः दुःखमयलोकः। तत् कर्मफलानुगुण्येन सुखं वा सुखलोकं वा दुःखलोकं वा नायाति, किन्तु ईश्वरेच्छया एव सुखमयलोकं दुःखमयलोकम् आयाति।
अस्मन् लोकस्तु कर्मफलस्य कर्मणः फलरूपेण आयाति तत्र सुखभोगो वा दुःखभोगो वा भवति तस्मिन् लोके। अतएव प्राणिनः कर्मफलस्य उपभोगस्थानं तत् उपभोगस्थानं लोकः उच्यते। तान् लोकान् अहं सृजयेति। अत्र अनेन ज्ञायते ईश्वरः जीवार्थं सृजति, न केवलं जीवानां प्रयोजनाय सृजति, जीवदृष्ट्या सृजति इति अयं विशेषः। द्वैतिनः अद्वैतेतरे जनाः, अद्वैतेतरे वादिनः जीवार्थं सृजति इति मन्यन्ते। तथा अब्रह्ममतान्यपि ईश्वरः जगत् सृजति। यद् जगत् सृजति किमर्थम् इत्युक्ते तत्र प्रयोजनं पश्य। अद्वैतेतराः द्वैतिनः विशिष्टाद्वैतिनः मन्यन्ते ईश्वरः लोकान् सृजति, किन्तु तेषां प्रयोजनं मनुष्याणां प्रयोजनात्। अत्र भेदो अस्ति। भेदः कथं वक्तव्यः अधुना वदामि। अब्रह्ममतानि ब्रुवन्ति ईश्वरः जगत् सृजति न केवलं जीवानां कृते तु गौणं, किन्तु प्रमुखतया ईश्वरः आत्मार्थं सृजति। ते मन्यन्ते ईश्वरः जगत् आत्मार्थं सृजति। आत्मार्थं सृजति इत्युक्ते को अर्थः? ईश्वरस्य कश्चन आयोजनं भवति। आयोजनमित्युक्ते कश्चित् प्लान् भवति। तत् जीवानां सर्जने अपि, जीवानां सृष्टौ अपि तस्य कश्चन अभिप्रायो वर्तते। अहं महान्, अहं महीयान् इति आत्मनः महत्त्वप्रकटनाय ईश्वरः सृजति इति अब्रह्ममतानि मन्यन्ते। ईश्वरः आत्मनः महत्त्वप्रकटनाय अहम् एतादृश महान् अहम् अस्मि इति जीवेभ्यो दर्शयितुमिच्छति। अहं सर्वस्वतन्त्रः सर्वसमर्थः यथेष्टं कर्तुं शक्नोमि इति यथेष्टाचरणे समर्थः। ईश्वरः यथेष्टाचरणे समर्थः इति स्वकीय यथेष्टाचरण सर्वशक्तिमत्व प्रदर्शनाय जीवान् सृष्ट्वा जीवार्थं जगत् सृष्ट्वा तत्र दर्शयति। अतएव तस्य कश्चन अभिप्रायो वर्तते। तस्य अभिप्राय इत्युक्ते संकल्पः। संकल्प इत्युक्ते अभिलाषायाः किमुच्यते पूरणाय, स्वाभिलाषायाः पूरणाय ईश्वरः जगत् सृजते इति अब्रह्ममतानां सिद्धान्तः। अब्रह्ममतानां सिद्धान्तानुगुण्येन ईश्वरः आत्मनः अभिलाषायाः पूरणाय, आत्मनि कश्चन इच्छा अस्ति, कामः अस्ति ईश्वरस्य, स्वकामस्य पूरणाय जीवान् सृष्ट्वा तेभ्यो आत्मनः महिमानं प्रदर्शयितुमिच्छति। अतएव जगत् सृष्ट्वा तान् एवं शास्ति मामेव विश्वस्य ममैव विश्वासं कुरु, तर्हि एवं कृते सति तव मरणानन्तरं एकमेव जन्म, मरणानन्तरं शाश्वतं तव स्वर्गं दास्यामि इति, नो चेत् शाश्वतनरकं प्रेषयामि इति स्वर्गनरकौ सृष्ट्वा स्वर्गनरकौ ईश्वरः सृजति। तस्य स्वप्रियेभ्यः प्रियान् इत्युक्ते आत्मनि येषां विश्वासः अस्ति, आत्मतो ये बिभ्यति इत्युक्ते किं वक्तव्यं?
आत्मनि विश्वासवन्तः आत्मतो भीताः आत्मनि विश्वासवन्तः आत्मतो भीताः ये सन्ति तान् स्वर्गं प्रेषयितुमिच्छति स्वविरोधिनः नरकं प्रेषयितुमिच्छति। अत्र स्वर्गनरकप्रेषणे किं तात्पर्यं को अभिप्रायः ईश्वरस्य स महत्त्वप्रकटनमेव। ईश्वरः स्वमहत्त्वप्रकटनाय जीवान् सृष्ट्वा तस्य गतिं स्वाभीष्टानुगुण्येन तस्य गतिमपि निश्चित्य तेभ्यो आत्मनः महिमानं प्रकटयितुमिच्छति। यथेष्टं कर्तुं समर्थोऽहम् इति स्वकीयसामर्थ्यं तेभ्यः जीवेभ्यः प्रदर्शयति। तेन स्वमहिमा प्रकटिता भवति, तेन ईश्वरः सन्तुष्टो भवति। अत एव ते मन्यन्ते ईश्वरस्य इच्छा। भगवान किं देशे अल्लाह की हुकुम इति वदन्ति। हुकुम इत्यस्य अर्थः आज्ञा इति नार्थः। यद्यपि उर्दू भाषा शब्दः यदा हिंदी भाषाम् आनीतः भगवान का हुक्म है, राजा का हुक्म है। हुक्म मीन्स आज्ञा, आदेशः। किंतु मतग्रंथे हुक्म शब्दस्य अर्थः आज्ञा इति न भवति। हुक्म इत्युक्ते तस्य संकल्पः, तस्य इच्छा, तस्य अभिलाषा। हुक्म शब्दः सिक् मते अपि सिक् ग्रंथेषु अपि प्रयुज्यमानः दृश्यते। तत्रापि हुकुम इत्युक्ते ईश्वरस्य भगवतो हुकुम इत्युक्ते तस्य संकल्पः, तस्य अभिलाषा, तस्य अभीष्टम्। ईश्वरस्य अभीष्टं यदस्ति तत् हुकुम उच्यते। हुकुम इति सामान्य उर्दू भाषायां हिंदू भाषायां आज्ञा इत्यर्थः, आज्ञा। किंतु स अन्यः अर्थः। किंतु मतग्रंथे हुकुम इत्यस्य ईश्वरस्य अभिलाषा भवति। सा अभिलाषा आत्मनः महत्त्वप्रकटनमेव। आत्मनः महत्त्वप्रकटनाय तथा करोति, जगत्सृजति। सृष्ट्वा यो मामेव विश्वस्यति, यो मत्तो बिभेति तम एव अहं स्वर्गं प्रेषयिष्यामि। तत्र पुण्यं पापं वा करणेन किमपि तात्पर्यं। पुण्यपापकरणमित्युक्ते ईश्वरस्य अत्र पश्य अस्मन्मते अत्र पश्य भेदं पश्य। द्वैतिनः द्वैतिनः इत्युक्ते अद्वैतेतरेषां सिद्धान्तेषु किं भवति? ईश्वरः सृजति, किंतु जीवार्थं सृजति, जीवानां प्रयोजनाय। जीवानां पूर्वकर्माणि सन्ति, तत्कर्म मनुष्यलोकः सृज्यते कर्मणाम् आचरणाय। कर्म आचरणाय अवकाशः दीयते जीवानां कृते। कर्म वा उपासनं वा आचर्य तस्य फलानुभवाय नरकं वा स्वर्गं वा ब्रह्मलोको वा अस्ति। एवं जीवानाम् अनुग्रहायैव जगत्सृजति ईश्वरः इति ते अद्वैतेतरे मन्यन्ते। तेषां सिद्धान्तानुगुण्येन किं भवति? ईश्वरः जीवानां कृते जगत्सृजति इति। किन्तु अद्वैतसिद्धान्ते अस्ति पश्य, जीवानां कृते सृजति इति सत्यं, किंतु जीवदृष्ट्यैव सृजति इति अयं तु अतिरिक्तः अद्वैतिनां पक्षे। अब्रहं मतानां पक्षे ईश्वरः आत्मार्थं सृजते, जीवार्थं न सृजति। जीवार्थं न सृजत्येव।
जीवाः अपि आत्मार्थं सन्ति, ईश्वरार्थं जीवाः सन्ति, ईश्वरार्थं जीवाः सन्ति, ईश्वरार्थं लोकाः सन्ति, ईश्वरार्थं जीवानां सृष्टिः, जीवानां व्यापारः सर्वोपि ईश्वरार्थमेव अस्ति। किन्तु अद्वैतेतरे हिंदूमतांतर्गत अद्वैतेतर सिद्धान्ताः मन्यन्ते ईश्वरः सृजति सत्यं, किन्तु ईश्वरः आत्मार्थं न सृजति, जीवार्थं सृजति इति अयं भेदः। अस्मत् अद्वैतेतरे सिद्धान्तिनः मन्यन्ते ईश्वरः सृजति इति सत्यं, किन्तु आत्मार्थं न सृजति, जीवानां कृते सृजति इति। किन्तु अयं भेदः अस्ति, जीवानाम् अनुग्रहकारकः ईश्वरः, जीवानाम् अनुग्रहाय एव सृजति, न तु आत्मनो महिम्नः प्रकटनाय। यथा अब्रहं मतानि मन्यन्ते आत्मनः महिम्नः प्रकटनाय, आत्मनः महत्वप्रकटनाय एव सृजति, न तु जीवार्थं सृजति इति ते मन्यन्ते। अस्मत् अद्वैतेतरे सिद्धान्तवादिनः किं मन्यन्ते? ईश्वरः सृजति, किन्तु आत्मनः महत्वप्रकटनाय न सृजति, किन्तु जीवान् अनुग्रहीतुं सृजति, जीवान् अनुग्रहीतुं, जीवानाम् अनुग्रहायैव सृजति इति मन्यन्ते। अद्वैतिनः किं मन्यन्ते? अद्वैतिनस्तु अब्रहं मतानां सिद्धान्तं न कथञ्चित् अङ्गीकुर्वन्ति, तत्तु सर्वथा दोषदुष्ट एव। ईश्वरस्य स्वभावे एव कलङ्कमापादयति। ईश्वरः आत्मार्थं सृजते, तस्य अभिलाषा आसक्तिरस्तीति कल्पनमेव न युज्यते, कल्पनमेव अशिष्टकल्पना। ईश्वरस्य कल्पना एव अशिष्टकल्पना, अत एव तादृशकल्पना शास्त्रमेव न भवति इति अस्मत् अद्वैतिनः अथवा द्वैतिनो वा अद्वैतेतरे वा यदि हिन्दूधर्मः वैदिकधर्मः एतत् सर्वथा नाङ्गीकरोति, एतत् सर्वमपि निराकरोत्येव। ईश्वरस्य आसक्तिरस्ति, ईश्वरस्य मोहः अस्ति, ईश्वरस्य इच्छा अस्ति इति न केनचित् अङ्गीक्रियते। अद्वैतिभिर्वा अद्वैतेतरैर्वा अस्मत् भारतीयवादिभिः न केनचित् तथा अङ्गीक्रियते। ईश्वरस्य आशा अस्ति, ईश्वरस्य किमुच्यते कामः अस्ति इति कल्पनं तु अशिष्टकल्पना। ईश्वरस्वभावस्यापि कलङ्कमेव आपादयति। एवं यश्चिन्तयति सोऽपि ईश्वरस्य किमुच्यते अवगन्ता न भवति, ईश्वरस्य ज्ञानी न भवति, तत् अज्ञानी एव भवति, तत् ईश्वरस्वरूपं भवितुं न शक्नोति इति ते मन्यन्ते। अत एव अस्मत् अद्वैतिनो वा अद्वैतेतरे वा सर्वेपि आहत्य सर्वेपि सम्प्रतिपत्या इत्युक्ते ऐकमत्येन एकीभूय सर्वेपि सर्वसम्प्रतिपत्या सर्वाङ्गीकारेण अस्मिन् विषये अस्माकं भारतीयमतानां सर्वेषाम् अङ्गीकारः अस्ति। अस्मिन् विषये ते ईश्वरः स्वाभिलाष पूरणाय जगत् सृजति, जीवान् सृजति, जगदपि सृजति स्वमहत्वप्रकटनाय इति एतत्तु सर्वथा न युज्यते इति सर्वैरपि निराक्रियते। किन्तु अद्वैतेतरे मन्यन्ते ईश्वरः सृजते सत्यं, किन्तु तत्र आत्मनः महत्वप्रकटनाय न सृजति, किन्तु जीवानाम् उपकाराय सृजति, अनुग्रहेण सृजति। ईश्वरः स्व अभिलाषस्य पूरणाय कामस्य पूरणाय न करोति, किन्तु कामतृप्तये न करोति, किन्तु अनुग्रहेण करोति इति मन्यन्ते। लोकानाम् अनुग्रहाय, लोक इत्युक्ते जीवानाम् अनुग्रहायैव जगत् सृजति इति मन्यन्ते। तत्तु अद्वैतिनोपि अङ्गीकुर्वन्ति। लोकस्य जीवानाम् अनुग्रहाय, जीवानां
कर्म आचरणस्य अनुकूलत्वाय कर्माचरणाय अनुकूलत्वाय कर्मफलभोगस्य अनुकूलत्वाय कर्मफलभोगस्य अनुकूलत्वाय कर्माचरणस्य अनुकूलत्वाय जगत्सृजति केवलम् अनुकम्पया केवलं करुणया सृजति ईश्वरः। ईश्वरस्य कामो नास्ति किन्तु अनुग्रहो अस्ति। तत्र प्रयोजनं जीवानां प्रयोजनम् ईश्वरस्य अनुग्रहमात्रम् इत्ययं विषयः। के द्वैतिनो वा अद्वैतिनो वा सर्वेपि समानतया एतत् अङ्गीकुर्वन्ति। सर्वे अपि भारतीयमतानि सर्वाण्यपि समानतया इमं विषयम् अङ्गीकुर्वन्ति। किन्तु अद्वैतिनाम् अत्र कश्चन इतोपि अंशः अतिरिक्त अंशः अस्ति। यद्यपि ईश्वरः जीवानां कृते जगत् सृजति, जीवानां प्रयोजनाय अनुग्रहेणैव करोति, न तु स्वकीय आशया स्वकीयकामेन। अत्र जीवान् अनुगृह्णाति इति यदुच्यते तदपि जीवदृष्ट्यैव अस्ति। स्वदृष्ट्या जीवानां सृष्टिः एतत् सर्वं ब्रह्मदृष्ट्या नास्ति। ब्रह्मदृष्ट्या सर्वं ब्रह्मैव भवति, जीवदृष्ट्यैव तथा भाति इति अद्वैतिनां पक्षः। अत्र त्रयः पक्षाः सन्ति। अब्रहं मतवादिनां पक्षः, अद्वैतेतराणां पक्षः, अद्वैतिनां पक्षः, एवं पक्षत्रयं वर्तते। एवं किल अत्र भाष्यकाराः अद्वैतिनां पक्षं प्रत्युपस्थापयन्ति। ईश्वरः सृजति केवलम् अनुग्रहेणैव, करुणया सृजति। करुणया किमर्थं? जीवान् अनुग्रहीतुं। जीवान् न सृजति, जीवानां देहान् मात्र सृजति। अत्र अस्मिन् विषये जीवाः न सृज्यन्ते। अब्रहं मतानि मन्यन्ते जीवाः अपि सृज्यन्ते। अत्र तु जीवाः न सृज्यन्ते। अस्मत् भारतीयमतेषु सर्वेषाम् अयं समानविषयः। अद्वैतिनां वा अद्वैतेतरेषु वा अयं समानविषयः। कः? जीवाः न सृज्यन्ते। जीवानाम् अभिव्यक्तिर्भवति, जगदपि न सृज्यते, जगत् अभिव्यक्तिर्भवति। तत्र जीवानां देहेन्द्रियादिभिः योज्यन्ते, संयोज्यन्ते जीवाः। जीवानां देहादियोजनमेव भवति। किमर्थं? कर्माचरणाय देहेन्द्रियाणि अपेक्षितानि, कर्मफलभोगाय च देहेन्द्रियाणि अपेक्षितानि। एवं देहेन्द्रियादिभिः योजनमेव भवति इति। तत्रापि सूक्ष्मभेदो भवति। देहेन्द्रियैः संयोजनं क्रियते ईश्वरेण, तत्तत् लोकः प्रेष्यते स्वकीयपूर्वकर्मानुगुण्येन। अत्र ईश्वरस्य कारुण्यमेव दृश्यते, न किञ्चित् अन्यत्। ईश्वरस्य स्वमहिमा प्रकटनं नास्ति। अद्वैतिनो मन्यन्ते ईश्वरः जीवानाम् अनुग्रहायैव करोति, तत्र स्वकीयकामो नास्ति। किन्तु जीवानाम् अनुग्रहोऽपि जीवदृष्ट्यैव भवति, स्वदृष्ट्या तदपि नास्ति। स्वदृष्ट्या जीवाः न सन्ति, स्वदृष्ट्या पृथक् प्रपञ्चः लोकाः अपि न सन्ति। लोकाः जीवाः एते सर्वेपि ईश्वरदृष्ट्या पृथक् न तिष्ठन्ति, ते सर्वे अपि ब्रह्ममात्रतया तिष्ठन्ति इति अद्वैतिनां पक्षः। अस्तु, केनाभिप्रायेण आह लोकान् अम्भप्रभृतीन् प्राणिकर्मफलोपभोगस्थानभूतान् नु सृजेऽहम् इति। अनन्तरं द्वितीयं मन्त्रं पठामि। स इमान् लोकान् असृजत। ईश्वरः आदौ पश्यति, दर्शनानन्तरं संकल्पयति, संकल्पात् परं सृजति। एवं क्रमेण त्रयो विषयाः उच्यन्ते। ईश्वरस्य दर्शनं, संकल्पः, सृष्टिः इति। क्वचित् उपनिषत्सु एताः तिस्रः क्रियाः अनुक्त्वा कदाचित् एकः उच्यते, एका क्रिया उच्यते, कयाचित् क्रियाद्वयम् उच्यते, कुत्रचित्
क्रियात्रयमपि उच्यते। अत्र क्रियाद्वयम् उच्यते। किम् अहम् ईक्षता नो अत्रापि अस्ति ईक्षता सृजै इति संकल्पोऽपि अस्ति। पश्य स लोकान् सृजै स ईक्षता। ईक्षता इत्युक्ते ईक्षणं, लोकान् सृजै इति संकल्पः। इक सृष्टिस्तु क्रिया। अनंतर द्वितीय मंत्रे क्रिया उपदिश्यते। स इमान् लोकान् असृजत। ईश्वरः इमान् लोकान् असृजत। केते लोकाः? मूलमन्त्रं मंत्रार्थमेव पठामि, पश्चात् भाष्यार्थम्। अम्भो मरीचिर्मरम् आपः। अम्बः इति एको लोकः, मरीचिः मरीचीः इति दीर्घ ईकारान्तः मरीचीः मरम् आपः इति। एतेषां चतुर्णाम् अर्थः कः इत्युक्ते स्वयमेव मन्त्रः ब्रूते। मंत्रम् अग्रे पठामि, तत्रैव स्पष्टी भवति। अदो अम्बः परेण दिवं द्यौः प्रतिष्ठा। अम्बः उपरि लोकः अम्बः उच्यते। सी लोकाः उपरि लोकः अम्बः उच्यते। परेण दिवं द्यौलोकात् द्युलोकः इत्युक्ते स्वर्ग। स्वर्गलोकादपि उपरि यो भवति तत् अम्बः लोकः। अम्बः लोकः इति अम्भस् इति जलस्य नाम। अम्भस् इति जलस्य नाम। अतएव अम्भोलोकः इत्युक्ते जललोकः इत्यस्य अर्थः स्वर्गलोकादपि उपरि वर्तमानः। अत्र मंत्रे पश्य अदो अम्बः। अधः इत्युक्ते उपरि वर्तमानः। अदो अम्बः परेण दिवं। दिवम् इत्युक्ते द्युलोकस्य द्वितीय एकवचनं दिवं। द्यौ दिवम् इत्युच्यते। द्यौ दिवौ दिवः इति द्यौ शब्दः विचित्र शब्दः, ओकारान्त शब्दः। द्यौ शब्दः ओकारान्त शब्दः। द्यौ दिवौ दिवः। द्यां दिवौ किमुच्यते? दिवम् इति। दिवं दिवं द्यौ दिवौ दिवः। दिवं दिवौ दिवं दिवौ किं भवति? द्यौः भवति किं न स्मरामि, तत् द्रष्टव्यः पुनरेकवारं। द्युलोकः इत्युच्यते स्वर्गलोकः। अस्य शब्दस्य रूपः औकारान्तशब्दः। अयं विचित्रशब्दः विशेषतया अध्येतव्यः, न कुत्रचित् कस्मिंश्चित् अन्तर्भवति। अयं तु विचित्रशब्दः विशेषेण अध्येतव्यः। अस्तु। सो परेण दिवं द्युलोकात् परे वर्तते, द्युलोकात् परो वर्तते। द्यौः प्रतिष्ठा। द्यौ इत्युक्ते स्वर्गः। स्वर्गः तस्य प्रतिष्ठा इत्युक्ते आधारभूतः। द्युलोकात् उपरि वर्तमानः अस्ति स द्युलोकः, तस्य प्रतिष्ठा भवति, आधारभूतो भवति अम्भोलोकस्य। इह अम्भोलोकस्य अधः आधारभूतः स्वर्गो भवति। स्वर्गादपि अधः मध्यमलोको भवति, तत् अन्तरिक्षलोकः। अन्तरिक्षलोकः एव मरीचयः। तत्र मूलमन्त्रे पश्य मरीचीः इत्युक्तं। मरीचीः इति द्वितीय बहुवचनं, तत् बहुवचनशब्दः। तत् भाष्ये स्पष्टं भवति। अधुना तु शब्दार्थमेव वदामि, अग्रे स्पष्टं भवति। भाष्ये भाष्यकारैरेव स्पष्टीक्रियते, विस्तरेण वर्ण्यते। ಅಂತರಿಕ್ಷಂ ಮರೀಚಯಃ, ಮರೀಚಿಗಳು ಬಹುವಚನ ಹೇಳ್ತಾ ಇದ್ದಾರೆ. ते ಅಂತರಿಕ್ಷಲೋಕಃ. ತೃತೀಯಂ ಪೃಥ್ವಿ ಮರಃ. ಮರಃ ಇತ್ಯುಕ್ತೆ ಮರ್ತ್ಯಲೋಕಃ ಇತಿ. ಮರೀಚಿಲೋಕಃ ಮಧ್ಯಮಲೋಕಃ ಅಂತರಿಕ್ಷಲೋಕಃ. ಅಧೋಲೋಕಸ್ತು ಪೃಥ್ವಿ ಮರಃ नो ಅಧೋಲೋಕೋ ನ अस्माकं लोकः. पृथ्वी इति मरः. मरः इत्यस्य अर्थः मर्त्यलोकः. मर्त्यलोकः पृथ्वी अस्माकं लोकः. चतुर्थः या अधस्तात्ता आपः. पृथ्वीतः अपि अधोलोकः यो अस्ति सः आपोलोकः उच्यते. पृथ्वीतः अधोलोकः इत्युक्ते प्राणिजन्म, पशुपक्षादीनां जन्म अथवा नरकलोकः। एतत्तु अधोलोकः. पृथ्वी मर्त्यलोकः. पृथ्वीतः उपरि विद्यमानः
को लोकः अंतरिक्षलोकः ततोपि उपरि विद्यमानः किं भवति अम्भोलोकः इति ब्रह्मलोकः इति भवेत्। एवम् एते लोकाः सृज्यन्ते। ओके, मंत्रः उक्तः। भाष्यं ಐ थिंक अनन्तरं पठामः। ಇವತ್ತು ಸಾಕು, ನಾಳೆ ಹೇಳೋಣ। ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ। ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ। ಹರಿ ಓಂ ತತ್ಸತ್।